तेषान्न खलु भवतो धीरतां कल्पयामि निःशब्दोऽपि प्रदिशसि जलं याचितश्चातकेभ्यः प्रत्युक्तं हि प्रणयिषु सतां ईप्सितार्थक्रियैव सम्प्रति मेघस्य प्रार्थनाङ्गीकारं प्रश्नपूर्वकं कल्पयति। अयं श्लोकः पठनीयः वा? सम्प्रति इदानीं मेघस्य प्रार्थनाङ्गीकारं यक्षेण प्रार्थना कृता मेघं प्रति एवं रूपः सन्देशः मम पत्न्यै यक्षिण्यै प्रापणीयः इति। परन्तु सः अङ्गीकृतवान् वा न वा? एतावद्दूरम् एकपक्षतया एष कथयन् वर्तते। मेघः शृणोति वा न वा न ज्ञायते। मेघः शृणोति वा न वा इत्यपि न ज्ञायते। तथा इदानीं न अस्यां कक्षायां न प्रायः महाविद्यालयेषु छात्राः शृण्वन्ति वा न वा न ज्ञायते। अध्यापकस्तु कथयन्नेव भवति। अध्यापकः किमर्थं कथयति? वेतनं स्वीकरोति तस्मात् कथयति। छात्राः शृणुयुः न शृणुयुः स्वतन्त्राः। तद्वत् मेघः श्रुतवान् वा न वा न ज्ञायते। अनन्तरं श्रुतमप्यर्थम् अङ्गीकृतवान् वा न वा न ज्ञायते। परन्तु किं करिष्यसि इति प्रश्नकरणं न करोति। प्रश्नकरणे कदाचित् प्रश्नकरणं प्रातिकूल्याय भवति। अतः प्रश्नमुखेन अङ्गीकारं सूचयति। अवतरणिकां लिखति मलिनाथः सम्प्रति मेघस्य प्रार्थनायाः अङ्गीकारं प्रार्थनायाः स्वीकारं प्रश्नपूर्वकं कल्पयति। प्रश्नमुखेन कल्पयति। लिखति कच्चित् सौम्य व्यवसितम् इदं बन्धुकृत्यं त्वया मे प्रत्यादेशात् न खलु भवतः धीरतां कल्पयामि निःशब्दः अपि प्रदिशसि जलं याचितः चातकेभ्यः प्रत्युक्तं हि प्रणयिषु सतां ईप्सितार्थक्रियैव। पश्यामः भवतां मनसि प्रतिभायां। हे सौम्य, सौम्य इति सम्बोधनं। सिद्धं जनं यत्र वात्सल्यम् अपि वर्तते स्नेहोऽपि वर्तते सौम्य इति सामान्यरूपेण आमन्त्रणं कुर्वन्ति। हे सौम्य इदं बन्धुकृत्यं मे मम इदं बन्धुकृत्यम् इदं यत् मया यद्यत् पूर्वं सर्गद्वयेन उक्तं तत् बन्धुकृत्यम्। अहं तव बन्धुः, भवांश्च मम बन्धुः। बन्धूनां मध्ये यत् कृत्यं कर्तुं योग्यं कृत्यं नाम एकः बन्धुः बन्ध्वन्तरं प्रति यद्यत् कर्तुं युक्तं भवति तादृशमिदं कार्यं मम बन्धुकार्यं वर्तते। तत् कच्चित् व्यवसितं कच्चित् इति प्रश्नः। नाम व्यवसितं नाम कदाचित् तारकादित्वादेव इतच् नाम व्यवसायः अस्य सञ्जातः इति व्यवसितं। व्यवसायः अस्य सञ्जातः इति व्यवसितं। व्यवसायः नाम प्रयत्नः। तारकाः अस्य सञ्जाताः इति तारकितं। कोरकाः अस्य सञ्जाताः इति कोरकितं। वृक्षः कोरकितो वृक्षः। कोरकं नाम कुड्मलानि। वृक्षे कुड्मलानि सञ्जातानि इत्यर्थः। तारकाः नाम नक्षत्राणि। अस्य सञ्जाताः नाम तारकितः आकाशः। तारकितः आकाशः इति तारकादित्वात् इतच् प्रत्ययः इति वदन्ति। नाम सामान्यतः स्थूलतया कथनार्थं मत्वर्थीय प्रत्ययानां यः अर्थः
स एव इतच् प्रत्ययस्यापि अर्थः मत्वर्थीय प्रत्यय गुणः अस्य अस्ति इति गुणवान् एवमेव तारकाः अस्य सन्ति इति न कथयामः अस्य सञ्जाताः इति कथयामः तारकाः अस्य सञ्जाताः इति तारकितम् इति कथयामः एवं व्यवसायः अस्य सञ्जातः इति व्यवसितम् नाम प्रयत्नम् आरब्धवान् कच्चित् एतत् प्रयत्नं करोति खलु इति प्रश्नकरणमुखेन तस्य अङ्गीकारं स्वयम् ऊहते स्पष्टं करोति वा न वा इत्युक्ते न इत्युक्ते एष मरिष्यति अतः करिष्यति खलु लोके वयम् एवमेव कथयामः अन्यजनः यदा अनङ्गीकारं वा कार्यं न कुर्यात् इति भीतिर्वर्तते तत्र वयं तस्य आज्ञां किञ्चित् पासिटिव् रूपेण कथयामः अवश्यं गमिष्यसि खलु इति तर्हि सः संकोचेन आम् इति संकोचेन स्पष्टरूपेण करिष्यति भवता इदं कार्यं कर्तुं शक्यते वा न वा इति प्रश्नकरणे कदाचित् न शक्यते इति वदेत् अतः मदर्थे भवान् इदं कार्यं करोति खलु इति कथनसमये प्रायः संकोचः आगच्छति अस्तु करोमि अनिच्छन्नपि अस्तु करोमि इत्येव कथयिष्यामि इति लोके समुदाचारः वर्तते तद्वत् कच्चित् व्यवसितं नाम व्यवसायम् अत्र करिष्यति खलु भवान् इति पृच्छति प्रत्यादेशात् न खलु कुत्रापि गतम् प्रत्यादेशात् न खलु भवतः धीरतां कल्पयामि स्पष्टम् अर्थम् आवगच्छामि प्रत्यादेशः नाम वस्तुतः लोके प्रत्यादेशः नाम तिरस्कारः प्रायः लोके सामान्य रूपेण प्रत्यादेशो नाम तिरस्कारः पाठः वर्तते वा कस्यचित् अत्र कोऽपि किमपि पाठान्तरमस्ति वा प्रत्यादेष्टुम् इति दत्तं परन्तु तत् मल्लिनाथेन स्वीकृतं पाठमिति न दत्तं प्रत्याख्यातुमपि प्रत्याख्यानम् इत्यपि अस्ति तुमुन्नन्तं वर्तते वा प्रत्याख्यातुम् इत्यपि अस्ति प्रत्याख्यातुं प्रत्यादेष्टुम् इति तुमुन्नन्तं वर्तते अनन्तरं प्रत्याख्यानम् इत्यपि वर्तते प्रत्याख्यानम् इत्यपि अधीरताम् अस्ति वा तदेव अपेक्षितं मया भवतः अधीरतां कल्पयामि ओके अधीरताम् इत्यस्ति चेत् साधु भविष्यति तत्र अवग्रहः वर्तते वा पाठभेदे तु दत्तम् अस्तु पश्यामः यथा कथञ्चित् अर्थस्य क्लेशः वर्तते पश्यामः प्रत्यादेशात् न खलु भवतः अधीरतां कल्पयामि नाम परन्तु मल्लिनाथः व्याख्याने एवं लिखति एकवारं व्याख्यानं पठामः अनन्तरमेव अत्र आगमिष्यामः न च ते तूष्णीं भावात् अनङ्गीकारं शङ्के अनङ्गीकारम् अत्र अङ्गीकारं ओहो अत्र न च अङ्गीकारं न शङ्के ओहो यतः ते स एव उचितः इत्याह प्रत्यादेशादिति प्रत्याख्यानं काठिन्यमस्ति अहमपि अद्यैव दृष्टवान् प्रत्यादेशात् इत्यस्य अत्र मल्लिनाथः
करिष्यामि इति प्रतिवचनात् इति लिखति। हाँ, करिष्यामि इति प्रतिवचनात् न भवतः धीरतां कल्पयामि नाम करिष्यामि इति प्रतिवचनं दत्तवान् वा न वा न ज्ञायते। वस्तुतः मम दृष्टौ मे इति वर्तते खलु, तदनन्तरम् अकारप्रश्लेषः भवितुमर्हति इति मन्ये। अप्रत्यादेशान् न खलु भवतो धीरतां कल्पयामि। सः करिष्यामि न करिष्यामि इति गर्जनमुखेन नोक्तवान्। मेघः एतत् श्रुत्वा गर्जनं न अकरोत्, इदं तु सत्यं। कुतः? अनन्तरपादे निःशब्दोऽपि इति वर्तते, अतः शब्दं न कृतवान्। अतः इदं श्रुत्वा मेघः ओम न इति किमपि नोक्तवान्। इत्युक्ते कोऽर्थः? मौनं स्थितवान्। तर्हि मौनं स्थितवान् इत्यस्य कथं प्रत्यादेशः नाम अङ्गीकारः। परन्तु मे इत्यनन्तरम् एकम् अवग्रहं कल्पयामश्चेत् पूर्वपादे कच्चित् सौम्य व्यवसितमिदं बन्धुकृत्यं त्वया मे प्रत्यादेशात् अनङ्गीकारात्, नाम प्रत्यादेशो नाम प्रतिवचनं, प्रतिवचन अभावात् कारणात् इति अर्थः। तदेव युक्तमिति अहं मन्ये। पश्यामः, तथा चिन्तयित्वा अग्रे गच्छामः, नो चेत् समयः अत्र पर्याप्तो नास्ति। अत्र मन्ये मल्लिनाथस्य व्याख्यायां वदति करिष्यामि इति वचनम् अहं न शृणोमि, ततः अहं धीरतां न कल्पयामि, गम्भीरत्वं न कल्पयामि, परन्तु एवं मन्ये यथा निःशब्दोऽपि तद् सत्यं, तद् स्पष्टं ममापि। न प्रत्यादेशात् करिष्यामि इति प्रतिवचनात् न शृणोमि इति कुत्र वर्तते? अनन्तरं मल्लिनाथ व्याख्यानं यथावत् पठतु। प्रत्यादेशात् करिष्यामि इति प्रतिवचनं, तस्मात् पूर्वं रचते तूष्णीं भावात् अनङ्गीकारं शङ्के, यतः ते तव एष एव उचितः इति। अनन्तरं प्रत्यादेशात् करिष्यामि इति प्रतिवचनात् भवतः तव धीरतां गम्भीरत्वं न कल्पयामि। तर्हि अहं किं वदामि, अवतारिकायां किं लिखितवान्? न च ते तूष्णीं भावात्, किमपि शब्दं न करोत्, तदेव अहमपि कथयन् अस्मि। मेघः किमपि प्रतिवचनं न दत्तवान्। तूष्णीं भावात्, तूष्णीं भावः यत्र वर्तते तत्र द्वेधा, अङ्गीकारोऽपि अनङ्गीकारोऽपि, परन्तु प्रायः मौनम् अर्धाङ्गीकारे इति कथयन्ति। अत एव वदति भवान् मौनम् आश्रितवान् इति कारणात् अनङ्गीकारं न शङ्के। भवतः अङ्गीकारः नास्ति, भवान् नाङ्गीकृतवान् इति नाहं चिन्तयामि, अङ्गीकृतवान् इत्येव चिन्तयामि। येन निःशब्दः सन्नपि चातकेभ्यो जलं ददाति इति आगच्छति। तर्हि मूले श्लोके प्रत्यादेशादिति भवेद्वा अप्रत्यादेशादिति भवेद्वा? अत्र प्रत्यादेशात् इत्यस्य करिष्यामि इति व्याख्यानं करोति। करिष्यामि इति तु सत्यं, परन्तु करिष्यामि इति प्रतिवचनात् इत्युक्ते प्रतिवचनं न दत्तवान् खलु। तूष्णीं भावादिति उपरिष्टादस्ति, अनन्तरं निःशब्दं चातकेभ्यो जलं ददाति इति वर्तते। एतत् हेतुद्वयेन प्रतिवचनं न दत्तवान् मेघः इति स्पष्टं। तर्हि मौनं प्रत्यादेशः न भवति वा? आम्, प्रत्यादेशः मौनं न भवति। प्रत्यादेशः मौनं न भवति। प्रत्यादेशो नाम लोके वस्तुतः तिरस्कारः अपि वर्तते। प्रत्यादिष्टास्मि शाकुन्तले वर्तते, तिरस्कृतास्मि इत्यर्थे वर्तते। ओके, दिशु धातोः योगार्थं स्वीकृत्य प्रत्यादेशो नाम प्रतिवचनम् इत्यपि अर्थं कल्पयितुं प्रभवामः, परन्तु अत्र प्रतिवचनं नास्ति खलु। अत एव अहं सूचयन् अस्मि, मे अनन्तरम् एकः अवग्रहः अस्माभिः कल्पनीयः। नाम पदच्छेदे पूर्वपादानन्तरं निःशब्दः अपि प्रदिशसि जलं याचितः चातकेभ्यः, ततः पूर्वं
कच्चित् सौम्या व्यवसितम् इदं बन्धुकृत्यं त्वया मे अप्रत्यादेशात् इति पदच्छेदं कुर्मः। प्रत्यादेशात् न खलु कल्पय, न खलु धीरतां कल्पय, न खलु अधीरतां कल्पय, न इत्येतत् कल्पयामि इत्यनेन अन्वेति। अतः एवं चिन्तयन्तु, सरलतया अर्थाय अप्रत्यादेशात् अप्रतिवचनात्, प्रतिवचनं किमपि न दत्तवान् इति कारणात् प्रतिवचनं किमपि न यच्छति पुरुषः, अहं पृच्छन् अस्मि, सः प्रतिवचनमेव एकम् इदं कार्यं करोति इत्युक्तवान्, सः किमपि तूष्णीम् एवमेव स्तब्धः तिष्ठति चेत् किं कल्पयाम्यहम्? तादृशकार्यं कर्तुं नेच्छसि इति कल्पयामि। इच्छा अस्ति चेत् ओम् इत्युक्त्वा धावति खलु, न धावितवान् ओम् इति नोक्तवान्, तर्हि तस्य तत् कार्यकरणे इच्छा नास्ति इत्येव मनसि आयाति। परन्तु वदति इदानीं तत् अस्य अनिष्टं, तस्य कार्य अकरणम् अस्य अनिष्टं वर्तते इति कारणात् यद्यपि भवान् मम प्रतिवचनं न दत्तवान् अस्ति, तथापि धीरताम् अथवा अधीरतां, तत्रापि अधीरताम् इति पाठम् अहं पश्यन् अस्मि। अधीरताम् अहं न कल्पयामि, ओ एतावत् कार्यं कर्तुम् अहं समर्थो न इत्यादि अधीरता कल्पनं भवद्विषये अहं न करोमि इति पासिटिव्ली ही इस् गोयिङ्ग् स्टेप् बै स्टेप्, यतः सः निःशब्दो वर्तते इति स्पष्टम् आयाति। अतः एवमेव निश्चित्य अग्रे गच्छामः, यदा अग्रे गमनं तु इष्टं। वयमपि तथा इदानीम् अत्र अधीरताम् अकल्पयित्वा अग्रे गच्छामः। साधु। अप्रत्यादेशादिति नाम यस्मात् भवान् प्रत्याख्यानं न कृतवान्, न वा तिरस्कारं कृतवान्, न वा प्रतिवचनं दत्तवान्, निःशब्दं स्थितवान् यस्मात्, तस्मात् अधीरताकल्पनं प्राप्तम्। एतत् कार्यं करणे अहं कदाचित् समर्थो न भवेयम् इत्यादि कल्पनं प्राप्तं, यदा समाधानं न वदति, परन्तु नाहं कल्पयामि। भवतः अधीरतां धैर्य एतत् कार्यकरणे उत्साहाभावं न कल्पयामि, कल्पनं प्रसक्तं, मौनेन कारणेन कल्पनं प्रसक्तं, तथापि न करोमि। कुतः न करोमि इत्युक्ते भवान् किं करोति, उत्तरपादे स्पष्टमस्ति, निःशब्दोऽस्ति प्रतिशसि जलं याचितश्चातकेभ्यः। याचितः सन् प्रार्थितः सन् चातकेभ्यः, चातकपक्षिविशेषः इति कथयन्ति, अस्य पक्षिणः असौ विशेषः, तत् साक्षात् मेघतः पतत् जलम् आकाशत एव पिबति, भूमितः जलं न पिबति चातकः। वर्ष ऋतौ मेघवर्षणं यदा भवति तदानीं साक्षात् आकाशे एव जलबिन्दून् पिबति इत्यादि कवयो वर्णयन्ति चातकपक्षिणां विषये। मन्ये ताः एव खलु, तथैव खलु गर्भमपि धत्ते न, घनगर्जितश्रवणेन बलाकानां गर्भधारणमिति कथयति। बलाका इति कश्चन पक्षिविशेषः, घनगर्जितं यदा शृणोति घनगर्जनेन तस्य गर्भधारणं भवति इत्यादि कवयः वर्णयन्ति। ओ सैन्टिस्ट् अङ्गीकुर्युर्वा न वा न ज्ञायते, चातकोऽपि भवेत् इति मन्ये, न वयं जानीमः। तर्हि याचितः सन् प्रार्थितः सन् अथवा अत्र अयाचितः इत्यपि भवितुमर्हति इति मन्ये। अस्ति वा? न याचयन्ति, परन्तु सः शब्दं न दास्यति, तथैव मुख्यः अस्ति खलु। चातकपक्षिणः सर्वदा याचन्ते एव मेघं प्रति। सत्यम्। ओके, याचितः सन् प्रार्थितः सन्, चातकैः प्रार्थितः सन् निःशब्दोऽपि, घनगर्जनं विनापि, शब्दम् अकुर्वाणोऽपि चातकेभ्यः जलं प्रतिशसि। अतः इदानीं मया प्रार्थितः सन् निःशब्दं तूष्णीं तिष्ठन्नपि भवान् मम कार्यं करिष्यति इत्येव अहं प्रत्येमि, न करिष्यति इति शङ्कां न करोमि।
अतः अधीरतां कल्पयामि इति धीरता सन्दर्भेऽपि अवग्रहः अपेक्षते। एवञ्च पाठे उभयत्र अवग्रहः, मे इत्यनन्तरमपि अवग्रहः, अनन्तरं प्रत्यादेशान् न खलु भवतो इत्यनन्तरमपि अवग्रहः स्थाप्यते चेत् योग्यः पाठः आयाति। अवगतं खलु महोदय? तत्र धीरता इति पदम् उपयुज्य सः मेघं प्रति वदति, भवान् धीरश्चेत् निश्चयं करोति। तत्र धीरता इति पाठे कथं समन्वयः इत्युक्ते वस्तुतः सर्वेषु पाठेषु अन्वयः कर्तुं शक्यते, किञ्चित् कालः अपेक्षते। धीरता इत्युक्ते प्रायः केचन तथा भवन्ति, धीराः ये भवन्ति ते बहु सरलतया ओं न इति न कथयन्ति, परन्तु कार्यं साधयन्ति। तादृश धीराः तादृशाः भवन्ति, ते अधिकतया न वदन्ति परन्तु कार्यं कृत्वा दर्शयन्ति। तथा अर्थं स्वीकृत्य धीरतां गम्भीरतां न कल्पयामि, परन्तु गम्भीरतां न कल्पयामि। गम्भीरता कल्पनम् उत्तमं खलु, गम्भीरता अकल्पनम् अनुत्तमं। नकारः वर्तते खलु, नकारः वर्तते खलु। एवं चिन्तयितुं शक्यते वा? गम्भीरता विषये एव अहं भवतः कुत्र अस्ति भवतः गम्भीरता स्तरः इति अहं न कल्पयामि। परन्तु एषः मलिनाथोऽपि तथैव लिखति। अर्थः तु एकः, डबल् नेगेटिव्। न कल्पयामि इत्युक्ते मल्लिनाथः सम्यक् करोति। धीरता पाठे मल्लिनाथस्य व्याख्याने कल्पयामि इत्यस्य समर्थये इति लिखति। कल्पयामि इत्युक्ते कल्पनां करोमि इति न, समर्थनं न करोमि। धीरता या भवति इदानीं दृश्यते, तस्याः धीरतायाः समर्थनम् अहं न करोमि इति कथयति। समर्थनं तदा अधीरता न भवति। अत्र इदानीं पाठभेदेषु क्लेशः। मम दृष्टौ भवताम् आनुकूल्याय अप्रतिवचनात् अप्रत्यादेशात् इति पाठं स्वीकुर्वन्तु, अधीरताम् इति पाठं स्वीकुर्वन्तु, सरलतया अन्वयो भवति। अत्र कर्तुं शक्यते। सन्धिवशात् तु अवग्रहम् उभयत्र स्थापयितुं प्रभवामः, व्याकरणम् अङ्गीकरोति, छन्दोभङ्गो नास्ति। तर्हि अर्थः एवम् आयाति। किमर्थं वृथा आयासं कुर्मः? रसोऽपि नास्ति। रसे आयासः योग्यः, नीरसे विषये आरोग्य वृथा प्रयासः किमर्थं करणीयः? हे सौम्या, मम बन्धुकृत्यं त्वया कच्चित् व्यवसितं कच्चित् नाम प्रारब्धं खलु। कुतः? अप्रत्यादेशात् प्रतिवचनाभावकारणात् ओं न इति भवता यस्मात् किमपि मुखमुद्घाट्य न कथितं, तस्मात् यस्मात् किमपि न कथितं भवता निःशब्दता आश्रिता, तूष्णीं भावः आश्रितः, तेन कारणेन भवतः संबंधे भवतः अधीरतां कार्यकरणे धैर्याभावम् उत्साहाभावं, कार्य मिशन स्वीकरणे अनुत्साहम्, अधीरतां नाम प्रायः लूज्ली अनुत्साहं न कल्पयामि, उत्साहमेव कल्पयामि। नाम भवान् मम बन्धुकृत्यं करिष्यति इत्येव विश्वसिमि। कुतः एतादृश विश्वासः मयि जायते भवति इत्युक्ते भवतः स्वभावः एतादृशो वर्तते। कः स्वभावः? याचितः सन् चातकेभ्यः, चातकपक्षिभ्यः निःशब्दः सन्नपि इदं स्वीकरोतु इति ओं न इति अनुक्त्वापि याचनानन्तरम् अपेक्षितं जलं चातकेभ्यो सर्वदा भवान् ददाति इति भवतः स्वभावः। एतादृश स्वभाववान् पुरुषः मम सन्देशं श्रुत्वा यदा तूष्णीं तिष्ठति तदानीं भवदीय स्वभाव परिज्ञान कारण बलेन अहं ममापि कार्यं निःशब्दः सन् करिष्यसि इत्येव स्वीकरोमि इति अर्थे वयं समन्वयं कुर्मः। महोदय, अत्र मे बन्धुकृत्यम् इत्यत्र देवदत्तस्य गुरुकुलम् इतिवत् प्रयोगः इत्यस्ति। एकदेशान्वयः। मे मम अस्मत् शब्दस्य अन्वयः कुत्र? बन्धुशब्दे खलु।
अस्मच्छब्दस्य अन्वयः कृत्येन भवति, बन्धौ भवति। तर्हि बन्धोः कृत्यं बन्धुकृत्यं मे इति पृथक् पदं जातम्। एवञ्च देवदत्तस्य गुरुकुलम् इति एकदेशान्वयः। एकदेशान्वयविषये महती चर्चा न करणीया। दोषः दोषः इति सर्वे कथयन्ति, सर्वे प्रयुञ्जते। तस्मात् नाम यथा भारते ड्रैविंग वामतः एव गन्तुं दक्षिणतः न गन्तव्यम् इति नियमः अस्ति। अस्ति नियमः, यथेच्छं गच्छामः। तद् अस्ति नियमः, यथेच्छं गच्छामः। सेकेंड क्लास स्लीपर क्लास मध्ये न आरोहणीयम् इति नियमः वर्तते, परन्तु सर्वे वयं गच्छामः। तद्वत् प्रत्युक्तं हि प्रणयिषु सताम् ईप्सितार्थक्रियैव। प्रणयिषु सताम् ईप्सितार्थक्रियैव प्रत्युक्तं। प्रणयिषु स्नेहवत्सु प्रणयः येषाम् अस्ति। येषाम् अस्ति इत्यत्र यकारः अन्तस्थः न लेखनीयः, अच् एकारः लेखनीयः। इदं शब्दस्य येषां मत्वर्थीय प्रत्ययाः यत्र यत्र व्युत्पाद्यन्ते तत्र गुणः येषाम् अस्ति इति गुणवन्तः इति लिखामः खलु। तत्र ए इत्युक्ते अन्तस्थः न, यरलाव न, अ आ इ ई एकार अजुर्न स्वरवर्णः। स्वरवर्णः एकारः, न तु अन्तस्थः एकारः। नापेक्षते। अस्माकं संज्ञाः सन्ति खलु, स्वरवर्णः एव लेखनीयः, एवं न चिन्तनीयम्। मत्वर्थीय व्युत्पत्तिषु सर्वत्र बहुव्रीहौ अन्तस्थः येषाम् इति। नाम यद् शब्दः सः, तस्य षष्ठी येषाम्। अत्र इदं शब्दस्य षष्ठी बहुवचनं येषाम् इति भवति, स्वरवर्णेन भवति। अस्तु, तत् सूक्ष्मांशः नापेक्ष्यन्ते। प्रणयिषु, प्रणयः येषु अस्ति अथवा एतेषु अस्ति इति प्रणयिनः, तेषु प्रणयिषु विषये सतां सत्पुरुषाणाम् ईप्सितार्थक्रियैव प्रत्युक्तं भवति। ईप्सितः यः अर्थः, ईप्सितः नाम आप्तुम् इष्टः ईप्सितः। आप्तुम् इष्टः ईप्सितः, सन् प्रत्ययः। आप्तुमिच्छा ईप्सा, आप्तुमिच्छा ईप्सा, आप्तुम् इष्टः ईप्सितः। ईप्सितश्च आप्तुं नाम प्राप्तुं। प्राप्तुम् इष्टः यो अर्थः, यः पदार्थः, तत्र अर्थक्रिया तत् तमर्थं प्रति अपेक्षितः यः प्रयत्नः, सः प्रयत्नः एव प्रत्युक्तं भवति, समाधानं भवति। नाम सत्पुरुषाः अहं नूनं करिष्यामि, अहं करिष्यामि, अवश्यं करिष्यामि, चिन्तां करोतु, न करोतु, एवमेवं बहु न कथयन्ति। कश्चित् प्रार्थयते चेत्, अत्यन्त उन्नत उत्तम पुरुषः प्रार्थयते चेत् श्रुत्वा किञ्चित् तूष्णीमेव तिष्ठति, कार्यं कृत्वैव दर्शयति। कार्यं कृत्वा दर्शनमेव तस्य प्रतिवचनं, मध्ये प्रतिवचनं न यच्छन्ति इति सत्पुरुषाणां स्वभावो वर्तते। तस्मात् भवान् एतावत् दूरम् अहं कथयन् अस्मि, मध्ये एकवारमपि ओं न इत्यपि नोक्तवान्, शृणोति वा न वा इत्यपि नोक्तवान्, तथापि अहम् आशाजीवी अस्मि, मदीयं कार्यं भवान् करिष्यति इत्येव चिन्तयन् अस्मि। यतो हि भवान् सत्पुरुषो वर्तते, योग्यो वर्तते, सर्वेषाम् अभिमतार्थं प्रदानं भवान् करोति इत्यादि किञ्चित् स्तौति। अवगतं खलु? एकवारं व्याख्यानमुखेनैव विग्रहवाक्यानि पश्यामः। हे सौम्या साधो, परन्तु व्याख्याने काठिन्यमस्ति मम। यथा अत्र व्याख्यानं वर्तते तत्र काठिन्यमस्ति, अत एव अहं परिवर्तितवान्। हे साधो, इदं मे बन्धुकृत्यं बन्धुकार्यं देवदत्तस्य गुरुकुलमितिवत् प्रयोगः एकदेशान्वयः। व्यवसितं कच्चित् करिष्यामीति निश्चितं किम्? व्यवसितं कच्चित् नाम करिष्यामीति निश्चितमित्येव चिन्तयामि। कच्चित् कामप्रवेदने, कामप्रवेदनं नाम अभिप्रायज्ञापनं कामप्रवेदनं। कामप्रवेदनं नाम कः अर्थः?
अभिप्रायस्य प्रवेदनं कथनं कामप्रवेदनं तर्हि नचते तूष्णीं भावात् अनङ्गीकारं शङ्के परन्तु भवान् किमपि उत्तरं न दत्तवान् तेन कारणेन भवतः मनसि कार्यकरणे अङ्गीकाराभावः इति शङ्कां न करोमि यतः ते स एव उचितः भवान् मौनमेव तिष्ठति इति भवतः स्वभावसिद्धो धर्मः यतोहि प्रार्थितेभ्यः सर्वेभ्यः भवान् मौनमेव तत्तद् यद् दातव्यं तद् दास्यति इति वयं पश्यामः तर्हि इदानीमपि मौनं स्थित्वैव मम वचनं स्वीकृत्य भवान् मम कार्यं करोति इति विश्वसिमि प्रत्यादेशात् करिष्यामि इति प्रतिवचनात् उक्तिराभाषणं वाक्यम् आदेशो वचनं वचः इति शब्दार्णवे इत्युक्ते प्रत्यादेशो नाम तिरस्कारः इति लोके प्रायः वर्तते अत्र प्रतिवचनम् इति स्वीकृतवान् खलु तादृश अर्थलेखनसन्दर्भे किञ्चित् इतस्ततः अर्थलेखनसन्दर्भे एते कोशम् उल्लिखन्ति उक्तिः आभाषणं वाक्यम् आदेशः वचनं वचः इति शब्दार्णवकोशः भवतः तव धीरतां गम्भीरत्वं न कल्पयामि न समर्थये खलु तर्हि कथम् अङ्गीकारज्ञानम् अहम् अङ्गीकृतवान् इति ज्ञानं भवतः मनसि कथमागतं तर्हि यदा अहं नोक्तवान् अङ्गीकरोमि इति तर्हि भवतः मनसि अङ्गीकृतवान् इति कथमागतम् इत्युक्ते तत्राह याचितः सन् निःशब्दोऽपि निर्गर्जितोऽपि निःशब्दोऽपि इस् इक्वल् टु निर्गर्जितोऽपि दट् इस् इक्वल् टु अप्रतिजानानोऽपि जानानः मीन्स् प्रतिज्ञाम् अकुर्वाणोऽपि प्रतिजानानः इत्युक्ते प्रतिज्ञां कुर्वाणः अप्रतिजानानः प्रतिज्ञाम् अकुर्वाणः सन्नपि चातकेभ्यः जलं प्रदिशसे इस् इक्वल् टु ददासि युक्तं चैतत् इत्याह हि यस्मात् सतां हि इस् इक्वल् टु यस्मात् सतां इस् इक्वल् टु सत्पुरुषाणां प्रणयिषु इस् इक्वल् टु याचकेषु प्रणयिषु इत्यस्य याचकेषु इति साक्षादर्थं लिखितवान् अस्ति याचकेषु विषये ईप्सितार्थ क्रियैव खलु क्रियैव ईप्सितार्थ क्रियैव अपेक्ष इस् इक्वल् टु अपेक्षितार्थ सम्पादनमेव प्रत्युक्तं भवति इस् इक्वल् टु प्रतिवचनं भवति क्रिया केवलम् उत्तरम् इत्यर्थः रघुवंशे क्रिया केवलम् उत्तरम् इति लिखति खलु कालिदासः तत्र उच्यते तत्र अद्भुतं श्लोकं वदति योग्य मलिनाथः गर्जति शरदि न वर्षति शरदृतौ मेघः गर्जति किन्तु न वर्षति वर्षति वर्षासु निस्वनो मेघः वर्षासु वर्षाकाले मेघः निस्वनः गर्जनं विना वर्षति नीचो वदति न कुरुते करोमि अवश्यं भवतः कृते एतावत् कार्यं न करोमि चेत् कस्मै अन्यस्मै करिष्यामि इत्यादि एतावत् दूरम् उक्त्वा तत्क्षणं ततः गत्वा लिफ्ट् अवतीर्य न दृश्यते तदनन्तरं पुनः षण्मासपर्यन्तं मुखमेव न दर्शयति नीचो वदति न कुरुते न वदति सूचनः करोत्येव सूचनः न वदति परन्तु करोत्येव इति भावः तात्पर्यार्थं सम्यक् मन्ये मल्लिनाथस्यैव श्लोकः एषः भवितुमर्हति अन्यस्य श्लोको गर्जति शरदि न वर्षति वर्षति वर्षासु निस्वनो मेघः नीचो वदति न कुरुते न वदति सुजनः करोत्येव आर्या सम्प्रति स्वापराध समाधानपूर्वकं स्वकार्यस्य अवश्यं करणं प्रार्थयमानः मेघं विसृजति मेघस्य विसर्जनम् अद्य वर्तते आह्वानं मेघस्य विसर्जनं दुर्गामातुः आह्वानं विसर्जनम् अद्य मेघस्य विसर्जनं भविष्यति समयोस्ति वा अस्तु ओके बहु अत्र व्याख्यानं न पठामः अत्र किञ्चित् रसे गच्छामः
बहु सुंदर श्लोकः। एतत् कृत्वा प्रियमनुचित प्रार्थनावर्तिनो मे सौहार्दाद्वा विधुर इति वा मय्यनुक्रोश बुद्ध्या इष्टान् देशान् जलद विचर प्रावृषा संभृतश्रीः माभूदेवं क्षणमपि न ते विद्युता विप्रयोगः। लास्ट दट तेलुगु भाषायां कोसमेरुपु इति कथयन्ति। कोसमेरुपु इति कथयन्ति। लास्ट मध्ये किञ्चित् ट्विस्ट् तत् बहु सुन्दरं समग्रस्य सौन्दर्यम् आनयति। पश्यतु, एतत् कृत्वा प्रियम् अनुचित प्रार्थनावर्तिनः मे सौहार्दात् वा विधुरः इति वा मयि अनुक्रोश बुद्ध्या वा इष्टान् देशान् जलद विचर प्रावृषा संभृतश्रीः मा भूत् एवं क्षणमपि च ते विद्युता विप्रयोगः। कियत् दूरं विप्रयोगेण पीडितः एषः यक्षः इत्येतत् बहु सूक्ष्मया व्यञ्जनया अन्ते आशीर्वादेन कथयति। अनुचित प्रार्थनावर्तिनः मे, अनुचित प्रार्थनायां वर्तते इति अनुचित प्रार्थनावर्ती। अनुचिता च सा प्रार्थना च अनुचित प्रार्थना, न उचिता अनुचिता। अनुचिता च सा प्रार्थना अनुचित प्रार्थना, अनुचित प्रार्थनायां वर्तते इति अनुचित प्रार्थनावर्ती। तस्य अनुचित प्रार्थनावर्तिनः नाम मम प्रार्थनाकरणम् अनुचितमेव, परन्तु किं करोमि, अनुचिताः अपि प्रार्थनाः क्रियन्ते। लोके अस्माकं जीवनेपि बहुविध अनुचित वस्तुतः प्रार्थनासु अनुचिता एव अधिकभागाः भवन्ति। एवं खलु, मन्दिरे गत्वा भगवन्तं किं न प्रार्थयामहे, महत् एतावत् बहु लिस्ट् भवति, तत् 20-30 पेजेस् लिस्ट् अपि भवति। मन्दिरे प्रार्थनां कुर्मः, परन्तु तासां प्रार्थनानां सर्वासाम् अधिकारः अस्मासु वर्तते वा इति गणयामो वा? गणयामश्चेत् प्रार्थयितुं शक्नुमो वा? गणयामश्चेत् प्रार्थनां कर्तुं न शक्नुमः। अतः प्रायः वयमपि जीवने अनुचित प्रार्थनामेव आधिक्येन कुर्मः, उचितां प्रार्थनां कदा कदाचित् कुर्मः इत्येव लोकाचारो वर्तते। तद्वत् अनुचित प्रार्थनावर्तिनः मम एतत् प्रियं कृत्वा, प्रियं एतत् कार्यं कृत्वा कथं किमर्थं करणीयम् इति भवतः मनसि शङ्का आगच्छेत्। सौहार्दाद्वा एतावन्तं कालं वयम् एकस्मिन् स्थाने स्थित्वा आलापं कृतवन्तः खलु। साप्तपदीनं सख्यम् इति कथयन्ति। साप्तपदीनं सख्यम् अथवा वचन प्रतिवचनेन खलु सख्यम् इति आयाति। तेन कारणेन अहं भवतः सुहृद् जातः। सुहृद् जातश्चेत् सुहृदः कार्यम् उचितं वा अनुचितं वा, मित्रस्य कार्यं चेत् किञ्चित् करणीयमेव। मित्रस्य कार्यम् अनुचितम् इति पार्श्वे न स्था, सः मित्रमस्ति चेत् तस्य किञ्चित् करणीयम्। अपेक्षायां सत्य अनन्तरं तं तर्जयन्तु, अरे एतत् एवं न करोतु, भवतः कृते अहं कथमपि निर्वहन् अस्मि, परन्तु एतत् करणम् अनुचितमिति तं प्रतिबोधयन्तु, परन्तु कार्यं तु कुर्वन्तु। सौहार्दाद्वा एवं लोके वयं कुर्मः खलु। मित्रस्य कार्याणि बहूनि ईषद् अनुचितान्यपि वयं साधयामः। तस्य हेतुः सौहार्दाद्वा विधुर इति वा। विधुरः इत्युक्ते एक्चुअली मृतपत्नीकः विधुरः इत्युच्यते। अत्र विधुरः इत्युक्ते दूरदेशे पत्नी वियुक्तो वा इति अर्थः। नाम दूरदेशे यस्य पत्नी वर्तते तेन क्लेशम् अनुभवति, दुःखी इति कारणात् वा, अथवा मयि अनुक्रोश बुद्ध्या वा। एवं चित्रकूटपर्वते आहारं विना निद्रां विना सुखं विना आहिण्डमानं मां दृष्ट्वा एकम् अनुकंपा दृष्ट्या वा, अनुक्रोशो नाम अनुकंपा, दया दृष्ट्या वा यथा कथञ्चित् भवान् स्वीकरोतु मम मिशन्, मम इच्छा नास्ति, मम क्लेशो नास्ति, वार्तां तत्र प्रापयतु।
सौहार्दाद्वा विधुर इति वा मयि अनुक्रोश बुद्ध्या वा प्रियम् एतत् कार्यं कृत्वा इष्टान् देशान् जलद विचर। हे जलद इष्टान् देशान् विचर। अलका किं यत्र यत्र गन्तुं भवतः इच्छा वर्तते तत्र तत्र भवान् विचर। परन्तु एकाकी न प्रावृषा संभृतश्री। प्रावृड् नाम वर्षाकालः। प्रावृषा इति तृतीया एकवचनं। प्रावृषि प्रावृंषि प्रावृषा प्रावृड्भ्यां प्रावृड्भिः मन्ये योग्यतया आगतम् इति बुद्धिः नष्टा वर्तते। तद्भवतु प्रावृषा वर्षाकालेन वर्षाकालः संभृतश्री। मेघस्य शोभा संभृता वर्धिता कस्मिन् काले भवति? वर्षाकाले एव मेघः द्रष्टुं सुन्दरो भवति। अपि च मेघस्य यद् बलं वर्तते, मेघस्य यः आत्मा वर्तते जलं, तत् भूयसा प्रमाणेन वर्षाकाले भवति। अतः प्रावृषा वर्षाकालेन कारणेन संभृता श्रीः शोभा यस्य सः तादृशो भूत्वा इष्टान् देशान् विचर। परन्तु अन्ते चतुर्थवाक्यं वदति एवं क्षणमपि एकलिप्तकालार्थमपि ते तव विद्युता विप्रयोगः मम इव न भवतु। भवतः सकाशात् भवदीय नायिका या विद्युत् वर्तते, विद्युल्लता, लताकारेण सा नायिका वर्तते, मेघः नायकः। विद्युता सह भवतः क्षणार्थमपि अहमिव विप्रयोगः माहु इति कथनेन विप्रयोगेण कथम् एष पीडितः इति अन्ते पुनरेकवारं स्वकीयं सर्वस्वमपि तत्र मम यद् दुःखं तत् शत्रोरपि मास्तु इति खलु चिन्तयामः। अनुकम्पा महति दुःखे विद्यमानः पुरुषः कथयति अरे मम योऽसौ क्लेशः एषः शत्रोरपि मास्तु इति। प्रायः शत्रोः कृते वयं क्लेशम् इच्छामः, परन्तु कथनसमये एतादृशं दुःखं शत्रोरपि मा भूत् इति कथयामः खलु। तद्वत् विद्युता नायिकया सह विद्युल्लतया सह विप्रयोगः वियोगः ते तव क्षणमपि मा भूत्। मम तु एकवर्षपर्यन्तं, भवतः कृते एकक्षणार्थमपि कदाचिदपि विद्युल्लता भवन्तं परित्यज्य क्वचिदपि अन्तर्हिता न भवतु, भवान् सुखी भवतु, गच्छतु इति अनुमतिं दत्तवान्। इतोपि एषः मेघः अलकापुरीं गच्छति, तत्र पुनः देवः शपति इति अपि तत्र भीतिः अस्ति वा? एषः मेघः इदानीम् अलकापुरीं गत्वा सन्देशं ददाति किल, तत्र पुनः येन केन कारणेन देवस्य शापः अपि लभ्यते इति भीतिः अस्ति वा? कुबेरस्य शापः। कस्य कं प्रति? विद्युता विप्रयोगः इति न तथा केवलं मम यद् दुःखं तत् भवतः विषये भवतः मेघस्य नायिका तु विद्युदेव, तया सह भवतः विप्रयोगः क्षणार्थमपि मा भूत्। प्रायः दुःखस्थितौ विद्यमानः पुरुषः इतरेभ्यः एवमेव कामयति सहजसिद्धतया। वस्तुतः एतदन्ते एतद्वचनेन समग्रकाव्यस्य शोभा परिपुष्टा भवति। पुनरेकवारं विप्रयोगशृङ्गारभावः उद्दीपितो भवति। सः कीदृशे दुःखे वर्तते इति अनुक्तमेव तत्र प्रतिभाति। यतोहि प्रायः महति दुःखे विद्यमानाः पुरुषाः कथयन्ति एतादृशं दुःखं शत्रोरपि न भवेत् इति लोकभाषासु कथयन्ति। सामान्य दुःखेन कथयन्ति। गमनसमये किञ्चित् पतित्वा व्रणो जातश्चेत् तदा न कथयन्ति, प्रतिदुःखविषयेन सोढुम् अशक्यं यद् दुःखं यदा आपतति तदानीमेव तथा कथयन्ति एतादृशं दुःखं न कस्यापि भवतु न शत्रोरपि भवतु इति कथयन्ति। तद्वत् यद् दुःखं मम सम्पन्नम् एतादृशं दुःखं भवतः जीवने
कदापि मा भूदिति। परन्तु कदापि भवितुमेव नार्हति। मेघोऽस्ति चेत् विद्युत् भवत्येव। नैसर्गिक स्वभावसिद्धौ तौ द्वावपि पतिपत्नी रूपेण नायिका नायक रूपेण उत्प्रेक्ष्य कथयति। अथवा एवमपि तर्कितुं शक्यते प्रावुषा संभृतश्रीः इति वर्तते। प्रायः शरदादिषु विद्युतां विप्रयोगः भवत्येव। वर्षाकाले एव खलु विद्युताम् आधिक्यम् अनुभवामः। महोदय, मेघं प्रति उद्दिश्य सखे शब्दस्य उपयोगः कृतः तत्र। सखे इति बन्धुः इति। सखा स्नेहितः स्नेहसम्बन्धः। प्रायः लोकेऽपि अपरिचितमपि पुरुषं कदा कदाचित् सखे इति आह्वयामः खलु। तस्मात् शब्दात् अपि सः मेघस्य गुड विशेस् अपि तदपि दर्शयति। सत्यं तदपि अस्ति। हे जनदा सौहार्दात् सुहृद्भावात् हृद्भग सिन्ध्वन्ते पूर्वपदस्य च इति उभयपदवृद्धिः। नाम दशरथस्य अपत्यं पुमान् दाशरथी। तत्र पूर्वपदे वृद्धिः तद्धितेषु वर्तते। अत्र सुहृत् इति शब्दद्वयं वर्तते। प्रायः वृद्धिः इतरत्र आदौ एव वृद्धिं पश्यामः। उभयपदवृद्धिः न भवति, परन्तु क्वचित् उभयपदवृद्धिर्वर्तते इति कृत्वा सुशब्देपि वृद्धिः गता आगता सौ जातम्। हृदयशब्देपि वृद्धिं कृत्वा हार्दं जातं सौहार्दम् इति आगतम्। अतः हृद् भग सिन्ध्वन्ते पूर्वपदस्य च इति कारणेन उभयपदवृद्धिः। सौभाग्यं सौहार्दं भग सुभग सौभाग्यं उभयपदवृद्धिः। सिन्धु सिन्ध्वन्ते सिन्धु अन्ते स्यात्। शीतलं शैत्यं शीतं शैत्यम् आदिपदवृद्धिः। तत्तु शीतस्य भावः शैत्यम् एकत्र वृद्धिः वर्तते। पदद्वयं स्यात् उभयपदवृद्धिरपि बहुषु स्थलेषु वर्तते। तत्र सूत्रं कथयति इति उभयपदवृद्धिः। विधुरः वियुक्त इति हेतोर्वा विधुरं तु प्रविश्लेषे इत्यमरः। मयि विषये सप्तम्याः विषयोऽर्थः अनुक्रोशबुद्ध्या करुणाबुद्ध्या वा अनुकंपाबुद्ध्या वा अनिचित अनुचिता तव अननुरूपा या प्रार्थना। नाम कथम अनौचित्यं किम् अस्यां प्रार्थनायाम् इत्युक्ते प्रियां प्रति सन्देशं मेहरा इत्येवं रूपा तत्र वर्तिनो निर्बन्धपरस्य मे मम। नाम एकमेकं प्रति मित्रं प्रति मम प्रियायै इदं लेटर् स्वीकृत्य दत्वा आगच्छ इति कथनं किञ्चित् अनुचितं वर्तते। तथापि अनुचितप्रार्थनायां विद्यमानस्यापि मम एतत् सन्देशहरणरूपं प्रियं कृत्वा सम्पाद्य कृत्वा इज इक्वल टू सम्पाद्य प्रावृषा इज इक्वल टू वर्षाभिः स्त्रियां प्रावृट् स्त्रियां भूम्नि वर्षाः इत्यमरः। प्रावृट् शब्दः स्त्रीलिङ्गे वर्तते। तर्हि प्रावृट् प्रावृषौ प्रावृषः प्रावृट् प्रावृषि प्रावुंषि इति अहम् उक्तवान् नपुंसकलिङ्गे। तत् करेक्शन् कुर्वन्तु। स्त्रियां प्रावृट् इति वर्तते। स्त्रीलिङ्गे एव प्रावृट् शब्दो वर्तते। तस्मात् प्रावृट् प्रावृषौ प्रावृषः प्रावृषं प्रावृषौ प्रावृषः प्रावृषा प्रावृड्भ्यां प्रावृड्भिः प्रावृषे प्रावृड्भ्यां प्रावृड्भ्यः इत्यादि समानम् भवति चेदपि प्रवृषा भवितुमर्हति। परन्तु स्त्रियां प्रावृड् इति कोशः वर्तते खलु। नामलिङ्गानुशासनं खलु। प्रावृट् शब्दः नपुंसकलिङ्गे नास्ति, स्त्रीलिङ्गे एव वर्तते। प्रावृट् इत्युक्ते वर्षाकालः। मेघ प्रावृट् इत्युक्ते वर्षाकालः। प्रावृट् इत्युक्ते वर्षाकालः। स्त्रियां भूम्नि वर्षाः वर्षाः इत्येव वक्तव्यं। भूम्नि भूम्नि इत्युक्ते बहुवचने। वर्षा शब्दः बहुवचने एव प्रयुज्यते। वर्षासु इति कथनीयं। वर्षाकाले इत्यस्मिन् अर्थे वर्षासु इति कथनं। वर्षाकाले इति वक्तुं शक्यते।
कालशब्दस्य प्रयोगे एकवचनं साधु वर्षाशब्दमात्रेण वर्षाकालं यदा वयं निर्दिशामः तदानीं बहुवचने एव प्रयोगः करणीयः वर्षायाम् इति न वक्तव्यं वर्षासु इति वक्तव्यं भूम्नि वर्षाः इत्यमरः संभृतश्रीः उपचितशोभः संभृतं नाम उपचितं उपचितं नाम वृद्धिं गतं शोभा यस्य सः संभृता श्रीः यस्य सः संभृतश्रीः सन् इष्टान् स्वाभिलषितान् देशान् विचर यथेष्टदेशेषु विहरा इत्यर्थः देशकालाध्वगन्तव्या कर्मसंज्ञा ह्यकर्मणाम् इति वचनात् कर्मत्वम् तत्र देशान् विचर इत्युक्ते देशे कर्मत्वं कथम् इत्युक्ते तत्र सूत्रं वार्तिकं देशकालाध्वगन्तव्या कर्मसंज्ञा ह्यकर्मणाम् इति वचनात् कर्मत्वम् देशाः गन्तव्याः इत्युक्ते एवं मद्वत् क्षणमपि स्वल्पकालमपि ते इज इक्वल टू तव विद्युता इज इक्वल टू कलत्रेण इति शेषः विद्युता इत्युक्ते इज इक्वल टू नास्ति विद्युता इत्युक्ते विद्युल्लतया परन्तु कलत्रेण इति शेषः अत्र विद्युतः कलत्रभावं आरोप्य कथयति कलत्रेण इति शेषः इति शेषः इति यत्र यत्र व्याख्याने आगच्छति तत् तत्र इंपोर्ट करणीयं तत्र योजनीयम् इत्यत्रैव इति शेषः इति कथयन्ति मम इति शेषः इति लिखन्ति इत्युक्ते श्लोके मम इति पदं नास्ति परन्तु मम इति पदाभावे अन्वयः न सिद्ध्यति तत्र व्याख्यातारः मम इति शेषः इति लिखन्ति शेषो नाम इति शेषः इत्यनेन यं पदं निर्दिशन्ति तत् पदं तत्र योजनीयम् इत्यर्थः श्लोके योजनीयः अविद्यमानोऽपि योजनीयः अध्याहर्तव्यः इत्यर्थः अविद्यमानस्य शब्दस्य पूर्णम् अध्याहारः इत्युच्यते अध्याहर्तव्यः अध्याहारः इति शेषः विप्रयोगः विरहः मा भूतु मास्तु मा इति आशिषु लुङ् आशीर्लकारे लुङ् वर्तते मा भूतु अन्ते काव्यस्य नित्यत्वात् कुर्याद् आशिषमुत्तमां सर्वत्र व्याप्यते विद्वान् नायकेच्छानुरूपिणी इति सारस्वतालंकारे दर्शनात् काव्ये नायकेच्छारूपः अयम् आशीर्वादः प्रयुक्तः इति अनुसन्धेयः अन्ते काव्यस्य नित्यत्वात् कुर्याद् आशिषमुत्तमां काव्यं यस्मात् नित्यं वर्तते तस्मात् काव्यान्ते अवश्यमेव आशीर्वादः प्रयोक्तव्यः इति अस्माकं सम्प्रदायः काव्यलेखन नियमेषु एकः अन्यतमः नियमः वर्तते तेन स च आशीर्वादः कीदृशो भवति इत्युक्ते सर्वत्र व्याप्यते विद्वान् नायकेच्छानुरूपिणी नायकस्य या इच्छा तदिच्छा अनुरूपतया व्याप्तिं प्राप्नोति सः विद्वान् लेखकः कविः इति किञ्चित् अलङ्कारशास्त्रं वर्तते नाम ग्रन्थादौ मङ्गलं करणीयं ग्रन्थान्तेपि आशीर्वादः वक्तव्यः इत्यादि भरतवाक्यम् इति प्रायः नाटकेषु सर्वत्र अन्ते तथापि इदमस्तु इति नायकः स्वकीय इच्छां प्रकटयति नायकेच्छानुरूपिणीं नायकस्य इच्छायाः अनुरूपाम् आशिषं कविः लिखति अत्र नायकस्य इच्छा का भवतः पतिपत्न्योः मेघविद्युल्लतयोर्मध्ये क्षणार्थमपि विप्रयोगो मा भूत् इति या नायकेच्छा तदनुरूपिणी आशीर्वादः तदनुरूपः आशीर्वादः कविना अत्र विहितः इति महामहोपाध्याय कोलाचल मल्लिनाथ सूर्यविरचितया संगमयी समाप्तया सा इदानीं किमपि अवशिष्टमस्ति समयोपि जातः काव्यमपि समाप्तं श्वः किं कुर्मः तर्हि किमपि न वक्तव्यं सः अत्यन्तप्रसिद्धः व्याख्याता वर्तते प्रायः बहूनां नाटकानां बहूनां काव्यानाम् उत्तमोत्तमानां सर्वेषाम् एव व्याख्यानम् अकरोत् तस्य प्रतिज्ञा वस्तुतः
सार्थकप्रतिज्ञा वर्तते। आदौ सः लिखति मल्लिनाथः आन्ध्रदेशीयः, आन्ध्रदेशः एव 15th सेञ्चुरी मन्ये 15th सेञ्चुरी तस्य कालः 15 शताब्दे आसीत् इति कथयन्ति। पूर्वम् अनक्षरस्थः आसीत्। कथाविषये अहम् अधिकं न जानामि। कालिदासविषये कथाः रुचिर्न भवति मम। मराठदेशे अपि तस्य बहु महाराष्ट्रे कोलाचल ग्रामः अस्ति इति कथयन्ति। क्वचित् गोदावरी जिल्ला मध्ये एव अस्ति। वाटर् मध्ये वर्तते वा? भवितुमर्हति। तदेव इहान्वयमुखेनैव सर्वं व्याख्यायते मया। अन्वयमुखेनैव अहं व्याख्यानं करोमि। नामूलं लिख्यते किञ्चित् न अनपेक्षितम् उच्यते। इदम् एकं विशिष्टं तस्य वचनं। सर्वे अस्य वचनस्य अभिनन्दनं कुर्वन्ति। कथनं भिन्नं, कथनानुरूपं कार्यकरणं भिन्नं। मल्लिनाथः कथनानुरूपमेव अमूलं किमपि न लिखति। अत एव प्रत्यादेशशब्दस्य वचनं प्रतिवचनम् इति अर्थकरणसमनम् ईषदपि अर्थभेदं सः लिखति चेत् सपदि प्रमाणं दर्शयति, कोशं दर्शयति। प्रसिद्धार्थलेखने कोशं न दर्शयति, परन्तु ईषत् अपेक्ष सन्दर्भानुसारम् ईषत् भिन्नार्थे यदा एकस्य शब्दस्य अर्थं विवृणोति तदानीम् अवश्यमेव तस्य सपोर्ट् रूपेण अपेक्षितं कोशमपि सः निर्दिशति। न अमूलं लिख्यते किञ्चित्, अमूलं किमपि न लिख्यते मया। प्रमाणमस्ति चेदेव लिखामि, प्रमाणं नास्ति चेत् न लिखामि। तथा आमूलं लिख्यते किञ्चित् न अनपेक्षितम् उच्यते। अनपेक्षितं वस्तु अहं न कथयामि। यावदपि एक पाठकः एकं श्लोकम् अवगन्तुं यावतीम् अपेक्षां करोति तावतीमेव सामग्रीं दास्यामि। अहं जानामि इति कृत्वा बुद्धौ यद्यदस्ति तत्सर्वं न कथयामि, न अनपेक्षितम् उच्यते इति प्रतिज्ञावचनं तस्य। प्रायः व्याख्यातृषु इमां प्रतिज्ञां कृत्वा निर्व्यूढवत्सु प्रथमो भवति मल्लिनाथसूरिः। बहवः किञ्चित् शाखाचक्रणं कुर्वन्ति, परन्तु एषः न करोति। कानि कानि काव्यानि व्याख्यातानि? बहु सर्वाणि प्रायः यानि यानि भवन्तः स्मरन्ति तेषां सर्वेषां मल्लिनाथव्याख्या वर्तते। अन्ये व्याख्यातारः सन्ति वा? सन्ति। मेघस्यापि इदानीम् अनेनैव नाथः इति कस्यचित् व्याख्यानं त्रयाणां चतुर्णाम् उल्लेखं व्याख्याने स्वयं करोति। अत्र किञ्चित् मध्ये मध्ये तेषां खण्डनमपि करोति सन्ति। मेघसन्देशस्यापि बहवो व्याख्यातारः सन्ति, परन्तु मया तत्र सङ्कलनं न कृतम्।